अथ श्रीमन्नारायणीयम् त्रयस्त्रिंशत्तमं दशकम् अम्बरीशोपाख्यानम् वैवस्वताख्यमनुपुत्र नाभागनामक नरेन्द्रसुतोऽम्बरीशः सप्तार्णवावृतमहीदयितोऽपि रेमे त्वत्सङ्गिषु त्वयि च मग्नमनः सदैव त्वत्प्रीतये सकलमेव वितन्वतोऽस्य भक्त्यैव देव न चिरादभृताः प्रसादम् येनास्य याचनमृतेऽप्यभिरक्षणार्थम् चक्रं भवान् प्रविततारसहस्रधारम् सद्वादशी व्रतमथो भवदर्चनार्थम् वर्षन् दधौ मधुवने यमुनोपकण्ठे पत्न्या समं सुमनसा महती वितन्वन् पूजान् द्विजेषु विसृजन् पशुषष्टिकोटिम् तत्राथ पारणदिने भवदर्चनान्ते दुर्वाससास्य मुनिना भवनं प्रपेदे भोक्तो वृतश्च स नृपेण परातिशीलः मन्दं जगाम यमुनान् नियमान् विधास्यन् राज्ञाथ पारण मुहूर्त समाप्ति खेदात् वारैव पारणमकारि भवत्परेण प्राप्तो मुनिस्तदथ दिव्यदृशा विजानन् क्षिप्यन् क्रुधोद्धृतजटो विततान कृत्यां च तामसि धरां भुवनं दहन्तीम् अग्रेऽभिवीक्ष्य नृपतिर्न पदाच्च कम्पे त्वद्भक्तबाधमभिवीक्ष्य सुदर्शनन्ते कृत्यानलं शलभयन् मुनिमन्वधावीत् धावन्नशेष भुवनेषु भियास पश्यन् विश्वत्र चक्रमपि ते गतवान् विरिञ्चम् कः कालचक्रमतिलङ्घयतीत्यपास्तः शर्वय्ययौ स च भवन्तमवन्दतैव भूयो भवन्निलयमेत्य मुनिन्नमन्तम् प्रोचे भवानहमृषेणनु भक्तदासः ज्ञानन्तपश्च विनयान्वितमेव मान्यम् याह्यम्बरीशपदमेव भजेति भूमन् तावत् समेत्य मुनिना सगृहीतपादः राजापसृत्य भवदस्त्रमसावनौषीत् चक्रे गते मुनिरदादखिलाशिषोऽस्मै त्वद्भक्तिमागसि कृतेऽपि कृपाञ्च शंसन् राजा प्रतीक्ष्य मुनिमेकसमामनाश्वान् सम्भोज्य साधुतं ऋषु विसृजन् प्रसन्नम् भुक्त्वा स्वयं त्वयि ततोऽपि दृढं रतोऽभूत् सायुज्यमाप च समां पवनेशपायाः इति श्रीमन्नारायणीये अम्बरीशोपाख्यानं नाम त्रयस्त्रिंशत्तमं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते उत्तमं भगिनी धन्यवादः धन्यवादः Start Bhagini. कोरोना काल में राइट ऑन करेक्ट फाइल राइट कोरोना काल में
नमस्ते भगिनी। नमस्ते भगिनी। अथ श्रीमन्नारायणीयं त्रयस्त्रिंशत्तमं दशकम् अम्बरीषोपाख्यानम् वैवस्वताख्यमनुपुत्र न भागजातनाभागनामकनरेन्द्रसुतोऽम्बरीषः सप्तार्णवामहीदयितोऽपि रेमे त्वत्सङ्गिषु त्वयि च मग्नमनः सदैव त्वत्प्रीतये सकलमेव वितन्वतोऽस्य भक्त्यैव देव न चिरादभृथाः प्रसादम् येनास्य याचनमृतेऽप्यभिरक्षणार्थम् चक्रम् भवान् प्रविततारसहस्रधारम् सद्वादशी व्रतमथो भवदर्चनार्थम् वर्षं दधौ मधुवने यमुनोपकण्ठे पत्न्या समं सुमनसा महती वितन्वन् पूजान् द्विजेषु विसृजन् पशुषष्टिकोटिम् तत्राथ पारणदिने भवदर्चनान्ते दुर्वाससास्य मुनिना भवनं प्रपेदे भोक्तुवृतश्च स नृपेण परार्तिशीलः मन्दं जगाम यमुना नियमान् विधास्यन् राज्ञाथ पारणमुहूर्तसमाप्तिखेदात् वारैव पारणमकारि भवत्परेण प्राप्तो मुनिस्तदथ दिव्यदृशा विजानन् क्षिप्यन् क्रुधोद्धृतजटो विततानकृत्याम् कृत्यां च तामसि धरां भुवनं दहन्तीम् अग्रेऽभिवीक्ष्य नृपतेर्न पदाच्च कम्पे त्वद्भक्तबाधमभिवीक्ष्य सुदर्शनन्ते कृत्यानलं शलभयन् मुनिमन्वधावीत् धावन्न शेषभुवनेषु भियास पश्यन् विश्वचक्रमपि ते गतान् विरिञ्चम् कः कालचक्रमतिलङ्घयतीत्यपास्तः शर्वं ययौ स च भवन्तमवन्दतैव भूयो भवन्निलयमेत्य मुनिन्नमन्तम् प्रोते भवानहमृषेननुभक्तदासः ज्ञानन्तपश्च विनयान्वितमेव मान्यम् याह्यम्बरीषपदमेव भजेति भूमन् तावत् समेत्य मुनिना स गृहीतपादः राजापसृत्य भवदस्त्रमसावनौषीत् चक्रे गते मुनिरदादखिलाशिषोऽस्मै त्वद्भक्तिमागसि कृतेऽपि कृपाञ्च शंसन् राजा प्रतीक्ष मुनिमेकसमामनाश्वान् सम्भोज्य साधुतमृषिर्विसृजन् प्रसन्नम् भुक्त्वा स्वयं त्वयि ततोऽपि दृढन् रतोऽभूत् सायुज्यमाप च समां पवनेशपायाः इति श्रीमन्नारायणीये अम्बरीषोपाख्यानं नाम त्रयस्त्रिंशत्तमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते Bhagini, Uttamam. Only 2 places I'll ask you. 4th shloka, 4th pada, Bhagini. मन्दं जगाम यमुना नियमान् विधास्यन् Okay. 10th shloka, 3rd pada. भुक्त्वा स्वयं त्वयि ततोऽपि दृढन् रतोऽभूत् Dridham rato bhut. Dridham rato bhut. I said dridham only. Dridham said you? Okay. Actually, I heard Dridhan rato bhut. दृढं रतोऽभूत्. Okay. Okay. धन्यवादः. धन्यवादः भगिनी. Chant Begini. Namaste. Start.
Shall I start? Bhagini, Sharda Rajan. Okay. अथ श्रीमन्नारायणीयम् त्रयस्त्रिंशत्तमं दशकम् अम्बरीशोपाख्यानम् वैवस्वताख्यमनुपुत्र नभागजात नाभागनामक नरेन्द्रसुतोऽम्बरीशः सप्तार्णवावृतमहीदयितोऽपि रेमे वत्सङ्गिषु त्वयि च मग्नमनाः सदैव त्वत्प्रीतये सकलमेव वितन्वतोऽस्य भक्त्यैव देव न चिरादवृथाः प्रसादम् येनास्य याचनमृतेऽप्यभिरक्षणार्थम् चक्रं भवान् प्रविततारसहस्रधारम् सद्वादशी व्रतमथो भवदर्शनार्थम् वर्षन् दधौ कण्ठे समं सुमनसा महति वितन्वन् पूजान् द्विजेषु विसृजन् पशुषष्टिकोटिम् तत्राथ पारणदिने भवदर्चनान्ते दुर्वाससास्य मुनिना भवनं प्रपेदे भोक्तुवृत्तश्च सनृपेण परार्तिशीलः मन्दं जगाम यमुनान् नियमान् विधास्यन् राज्ञाथ पारणमुहूर्तसमाप्तिखेदात् द्वारैव पारणमकारि भवत्परेण प्राप्तो मुनिस्तदथ दिव्यदृशा विजानन् क्षिप्यन् क्रुधो धृतजटो कृत्यां च तामसि धरां भुवनं दहन्तीम् अग्रेऽभिवीक्ष्य नृपतिर्न पदाच्च कम्पे त्वद्भक्तबाधमभिवीक्ष्य सुदर्शनन्ते कृत्यानलं शलभयन् मुनिमन्वधावीत् धावन्नशेष भुवनेषु भियास पश्यन् विश्वत्र चक्रमपि ते गतवान् विरिञ्चम् कः कालचक्रमतिलङ्घयतीत्यपास्तः शर्वय्ययौ स च भवन्तमवन्दतैव भूयो भवन्निलयमेत्य मुनिं नमन्तम् प्रोचे भवानवमृषेणनुभक्तदासः ज्ञानन्तपश्च विनयान्वितमेव मान्यम् याह्यम्बरीश पदमेव भजेति भूमन् तावत्स्यमेत्य मुनिना स गृहीतपादः राजापसृत्य भवदस्त्रमसावनौषीत् चक्रे गते मुनिरदादखिलाशिषोऽस्मै त्वद्भक्तिमागसि कृतेऽपि कृपाञ्च शंसन् राजा प्रतीक्ष्य मुनिमेकसमामनाश्वान् सम्भोज्य साधु तमृषिं विसृजन् प्रसन्नम् भुक्त्वा स्वयं त्वयि ततोऽपि दृढं रतोऽभूत् सायुज्यमाप च स मां पवनेशपायाः इति श्रीमन्नारायणीये अम्बरीशोपाख्यानं नाम त्रयस्त्रिंशत्तमं दशकं समाप्तम् नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते Uttamam. Only because of the net issue, I was not able to hear first and second pada of third shloka, Bhagini. Okay, shall I repeat third shloka? Yes, please. स्वद्वादशी व्रतमथो भवदर्चनार्थं वर्षं दधौ मधुवने यमुनोपकण्ठे पत्न्या समं सुमनसा महति वितन्वन्
पूजान् द्विजेषु विसृजन् पशुषष्टिकोटिम् महतीं वितन्वन्ति दीर्घ यू नो यस् धन्यवादः धन्यवादः भगिनी धन्यवादः नमस्ते भगिनि नमस्ते भगिनी अथ त्रयस्त्रिंशत्तमं दशकम् अम्बरीशोपाख्यानम् वैवस्वताप्यमनुपुत्र नभागजात सप्तार्णवावृतमहीदयितोऽपि रेमे त्वत्सङ्गीषु त्वयि च मन्नमना सदैव त्वत्प्रीतये सकलमेव वितन्वतोऽस्य भक्तैव देव न चिरादभृतः प्रसादम् येनाशयार्चनमृतेऽप्यभिरक्षणार्थम् चक्रम् भवान् प्रविततारसहस्रधारम् सद्वादशी व्रतमथो भवदर्चनार्थम् वर्षं ददौ मधुवने यमुनोपकण्ठे पत्न्या समं सुमनसा महती वितन्वन् पूजान् द्विजेषु विसृजन् पशुषष्टिकोटिम् तत्रार्थपारणदिने भवदर्चनान्ते दुर्वाससास्य मुन्ना भवनं प्रपेदे भोक्तुर्तच्च सनृपेण परातिशीलः मन्दं जगाम यमुनान् नियमान् विधास्यन् राम्यार्थपारणमुहूर्तसमाप्तिच्छेदात् वारैव पारणमकारि भवत्परेण प्राप्तो मुनिस्तदत्त दिव्यदृशा विजानन् क्षिप्यन् क्रुद्धोद्धृतजटो विततान कृत्याम् कृत्यां च तामसि धरां भुवनं दहन्तीम् अग्रे विवीक्ष्य नृपतिर्न पदाच कंपे त्वद्भक्तबादमभिवीक्ष्य सुदर्शनन्ते कृत्यानलं शलभयन् वधावीत् धावन्नशेष भुवनेषु भियास पश्यन् विश्वत्र चक्रमपि ते गतवान् विरिञ्चम् कः कालचक्रमति लङ्घयतीत्यपास्तः शर्वय्ययो स च भवन्तमवन्दतैव भूयो भवन्निलयनेत्यमुनिनमन्तम् प्रोचे भवानहं वृषेणनुभक्तदासः ज्ञानं तपश्च विनयान्वितमेव मान्यं याह्यम्बरीशपदमेव भजेति भूमन् तावत् समेत्य मुनिना सगृहीतपादः राजापस्थित्य भवदस्त्रमसावनौषीत् चक्रे गते मुनिरदादखिलाशिषोऽस्मै त्वद्भक्तिमागसि कृतेऽपि कृपां च शंसन् राजा प्रतीक्ष्य मुनिनेकसमामना स्वान् सम्भोज्य साधु संऋषु विसृजन् प्रसन्नम् भुक्त्वा स्वयं त्वपि ततोऽपि दृढं रतोऽभूत् सायुज्यमाप च समां पवने सभायाः इति श्रीमन्नारायणीये अम्बरीशोपाख्यानं नाम त्रयस्त्रिंशत्तमं दशकं समाप्तम् नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते उत्तमम् ओन्ली फोर्थ श्लोका फर्स्ट pada भगिनी तत्रार्थपारणदिने भवदर्चनान्ते दुर्वाससास्य मुन्ना भवनं प्रपेदे फर्स्ट लेटर व्हाट यू से भगिनी तत्रार्थ और तत्रार्थ तत्रार्थ oh correct भगिनी and 10th shloka third pada भुक्त्वा स्वयं त्वयि ततोऽपि दृढं रतोऽभूत् सायुज्यमाप च समां पवनेशपायाः धन्यवादः भगिनी धन्यवादः
अथ श्रीमन्नारायणीयम् त्रयस्त्रिंशत्तमं दशकम् अम्बरीषोपाख्यानम् वैवस्वताख्यमनुपुत्र नभागजाता नाभागनामक नरेन्द्रसुतोऽम्बरीशः सप्तार्णवावृतमही दैत्योऽपि रेमे त्वत्संयुषुत्वै च मग्नमना सदैव प्रीतये सकलमेव वितन्वतोऽस्य भक्त्यैव देव न चिरादभृता प्रसादम् येनास्य याचनमृतेऽप्यभिरक्षणार्थम् चक्रं भवान् प्रविततार सहस्रधारम् सद्वादशी व्रतमथो भवदर्चनार्थम् वर्षं दधौ मधुवने यमुनोपकण्ठे पत्न्या समं सुमनसा महती वितन्वन् पूजान्ध्वजेषु विसृजन् पशुषष्टिकोटिम् तत्राथ पारणदिने भवदर्चनान्ते दुर्वाससास्य मुनिना भवनं प्रपेदे भोक्तुव्रतश्च स नृपेण परार्तिशीलः मन्दं जगाम यमुना नियमान् विधास्यन् राज्ञातपारणमुहूर्तसमाप्तिखेदात् वारैव पारणमकारि भवत्परेण प्राप्तो मुनिस्तदथ दिव्यदृशा विजानन् क्षिप्यन् क्रुधो धृतजटो विततान कृत्यां च तामसि धरां भुवनं दहन्तीम् अग्रेऽभिवीक्ष्य निपतिर्न पदाच्च कम्पे त्वद्भक्तबाद्धमभिवीक्ष्य सुदर्शनन्ते कृत्यानलं शलभयन् मुनिमन्वधावीत् धावन्न शेषभुवनेषु भियास पश्यन् विश्वत्र चक्रमपि ते गतवान् विरिञ्चम् कक्कालचक्रमदिलङ्घयतीत्यपास्तः शर्वय्ययौ स च भवन्तमवन्तैव भूयो भवन्निलयमेत्य मुनिन्नमन्तम् प्रोचे भवान्नः मृषेननु भक्तदासः ज्ञानन्तपश्च विनयावितमेव मान्यम् याह्यम्बरीशपदमेव भजेति भूमन् तावत् समेत्य मुनिना सगृहीतपादः राजापसृत्य भवदस्त्रमसावनौषीत् चक्रे गते मुनिरथादखिलाशिषोऽस्मै त्वद्भक्तिमाङ्गसि कृतेऽपि कृतां च शंसन् राजा प्रतीक्ष्य मुनिमेकसमामनाश्वान् सम्भोज्य साधु तमृषिं विसृजन् प्रसन्नम् भुक्त्वा स्वयं त्वयि तथोऽपि दृढं रथोऽभूत् सायुज्यमाप च समां पवनेशपायाः इति श्रीमन्नारायणीये अम्बरीषोपाख्यानं नाम त्रयस्त्रिंशत्तमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते Uttama, only certain places again I have to ask. Third shloka, fourth pada Bhagini. पत्न्या समं सुमनसा महती वितन्वन्
पूजान् द्विजेषु विसृजन् पशुषष्टिकोटिम् Correct, Bhagini. Sixth shloka, second pada. कृत्यां च तामसि धरां भुवनं दहन्तीम् अग्रे अग्रेऽभिवीक्ष्य निपतिर्नपदाच्च कम्पे Nripatir you are saying, I think. Na with नृप- vikaraha, nripatir. नृपतिर्न Nripatir. Yes. न. Nrino. Don't say nri. It रि- is nripatir. रिपतिर्न ओके Eighth shloka, third pada. ज्ञानन्तपश्च विनयान्वितमेव मान्यम् याह हरीशपदमेव भजेति भूमन् Vinayan vitameva. ओके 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 विनयान् ओके थैंक यू ओके Ninth shloka, fourth pada. त्वद्भक्तिमागसि कृतेऽपि कृपां च शंसन् Kripancha shamsan. कृपां च शंसन् ओके धन्यवादः. धन्यवाद नमस्ते भगिनी। नमस्ते भगिनी. अथ श्रीमन्नारायणीयं त्रयस्त्रिंशत्तमं दशकम् अम्बरीषोऽप्याख्यानम् वैवस्वताख्यमनुपुत्र नभागजातनाभागनामकनरेन्द्रसुतोऽम्बरीषः सप्तार्णवावृतमहीदयितोऽपि रेमे त्वत्सङ्गिषु त्वयि च मग्नमनः सदैव त्वत्प्रीतये सकलमेव वितन्वतोऽस्य भक्त्यैव देव न चिरादभृथाः प्रसादम् येनास्य याचनमृतेऽप्यभिरक्षणार्थम् चक्रं भवान् प्रविततारसहस्रधारम् सद्वादशी व्रतमथो भवदर्चनार्थं वर्षं दधौ मधुवने यमुनोपकण्ठे पत्न्या समं सुमनसा महती वितन्वन् पूजां द्विजेषु विसृजन् पशुषष्टिकोटिम् तत्राथ पारणदिने भवदर्चनान्ते दुर्वाससास्य मुनिना भवनं प्रपेदे भोक्तु वृतश्च स नृपेण परार्तिशीलः मन्दं जगाम यमुनान् नियमान् विधास्यन् राज्ञातपारणमुहूर्तसमाप्तिखेदात् वारैव पारणमकारि भवत्परेण प्राप्तो मुनिस्तदथ दिव्यदृशा विजानन् क्षिप्यन् क्रुधोद्धृतजटो विततानकृत्याम् कृत्याञ्च तामसि धराम् कृत्याञ्च तामसि धरां भुवनं दहन्तीम् अग्रेऽभिवीक्ष्य नृपतिर्नपदा च कम्पे त्वद्भक्तबाधमभिवीक्ष्य सुदर्शनन्ते कृत्यानलं शलभयन् मुनिमन्वधावीत् धावन्नशेषभुवनेषु भियास पश्यन् विश्वत्रचक्रमपि ते गतवान् विरिञ्चम् कः कालचक्रमतिलङ्घयतीत्यपास्तः शर्वैययौ स च भवन्तम वन्दतैव भूयो भवन्निलयमेत्य मुनिन्नमन्तम् प्रोचे भवानः मृषेण नु भक्तदासः
ज्ञानन्तपश्च विनयान्वितमेव मान्यम् याह्यम्बरीषपदमेव भजेति भूमन् तावत् समेत्य मुनिना सगृहीतपादः राजापसृत्य भवदस्त्रमसावनौषीत् चक्रे गते मुनिरदाधकिलाशिशोष्मै त्वद्भक्तिमागसि कृतेऽपि कृपाञ्च शंसन् राजा प्रतीक्ष्य मुनिमेकसमान मामनाश्वान् सम्भोज्य साधु तमृषिं विसृजन् प्रसन्नम् भुक्त्वा स्वयं त्वयि ततोऽपि दृढं रतो भूत् सायुज्यमाप च स मां पवनेशपायाः इति श्रीमन्नारायणीये अम्बरीषोपाख्यानं नाम त्रयस्त्रिंशत्तमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते 6th shloka, 3rd pada Bhagini. त्वद्भक्तबाधमभिवीक्ष्य सुदर्शनन्ते Yes, correct. 9th shloka, 3rd and 4th pada. चक्रे गते मुनिरदाधकिलाशिशोऽस्मै त्वद्भक्तिमागसि कृतेऽपि कृपाञ्च शंसन् Kripancha Shamsan. And that Muniradadakhila, Muniradada, that the gets stressed, Bhagini. Huh? So Okay. don't stress that. Muniradadakhila. Okay. Otherwise, okay. ಧನ್ಯವಾದ Dhanyawada, Bhagini. Start, Bhagini. Next devotee, please. Chant Makodaya. अथ श्रीमन्नारायणीयं त्रयस्त्रिंशत्तमं दशकम् अम्बरीषोपाख्यानम् वैवस्वताख्य मनुपुत्र नभागजात नाभागनामक नरेन्द्रसुतोऽम्बरीषः सप्तार्णवावृतमहीदयितोऽपि रेमे त्वत्सङ्गिषु त्वयि च मग्नमनाः सदैव त्वत्प्रीतये सकलमेव वितन्वतोऽस्य भक्त्यैव देव न चिरादभृथाः प्रसादम् येनास्य याचनमृतेऽप्यभिरक्षणार्थम् चक्रं भवान् प्रविततार सहस्रधारम् सद्वादशी व्रतमथो भवदर्चनार्थम् वर्षं दधौ मधुवने यमुनोपकण्ठे पत्न्या समं सुमनसा महती वितन्वन् पूजां द्विजेषु विसृजन् पशुषष्टिकोटिम् तत्राथ पारणदिने भवदर्चनान्ते
दुर्वाससास्य मुनिना भवनं प्रपेदे भोक्तुवृतश्च स नृपेण परातिशीलः मन्दं जगाम यमुनान् नियमान् विधास्यन् प्राज्ञातपारणमुहूर्त समाप्तिखेदात् वारैव पारणमकारि भवत्परेण प्राप्तो मुनिस्तदथ दिव्य दृशा विजानन् क्रुधो धधुर्तजटो विततान कृत्याञ्च तामसि धरां भुवनं दहन्तीम् अग्रेभिवीक्ष नृपतिर्न पदाच्च कम्पे त्वद्भक्तबाधमभिवीक्ष सुदर्शनन्ते कृत्यानलं शलभयन् मुनिमन्वधावीत् धावन्न शेषभुवनेषु धिया स पश्यन् विश्वत्र चक्रमपि ते गतवान् विरिञ्चम् कः कालचक्रमतिलङ्घयतीत्यपास्तः शर्वैययौ स च भवन्दतैव भूयो भवन्निलयमन्तम् प्रोचे भवानः मृषे ननु ज्ञानन्तपश्च विनयान्वितमेव मान्यम् याह्याम्बरीशपदमेव भजेति भूमन् तावत् समेत्य मुनिना स गृहीतपादः राजा प्रसृत्य भवदस्रमसावनौषीत् चक्रे गते मुनिरदादखिलाशिषोऽस्मै त्वद्भक्तिमागसि कृतोऽपि कृपाञ्च शंसन् राजा प्रतीक्ष मुनिमेकसमामनाश्वान् सम्भोज्य साधुतं ऋषि विसृजन् प्रसन्नं भुक्त्वा स्वयं त्वयि ततोऽपि दृढं रतोऽभूत् सायुज्यमाप च समां पवनेशपायाः इति श्रीमन्नारायणीये अम्बरीशोपाख्यानं नाम त्रयस्त्रिंशत्तमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते Fifth shloka, fourth pada, Mudya. भगिनी नंबर Fifth shloka, fourth pada. I was not able to hear properly. क्षिप्यन् क्रुधो विततान कृत्याम् Your voice is low, I think, or net issue. Please repeat one more time. क्षिप्यन् क्रुधो दधृतजटो विततान कृत्याम् That halanta da need not to be said, no, Bhagini. So, Mohdya, krudho dhruta jato. Krudho dhruta jato. क्षिप्यन् क्रुधो धृतजटो विततान कृत्याम्. Seventh shloka, second pada and fourth pada. विश्वन्न चक्रमपि ते गतवान् विरिञ्चम् सर्वैययौ स च भवन्तमवन्दतैव विश्वत्र चक्रमपि ते गतवान् विरिञ्चम्. Eighth shloka, first and fourth pada. भूयो भवन्निलयमेत्य मुनिन्नमन्तम् याह्याम्बरीशपदमेव भजेति भूमन्. You are saying yahya, but it is yhya only. Yahyambarisha. Don't say it dirgha. Shya is rasva only. याह्यम्बरीशपदमेव भजेति भूमन्. Yes. Ninth shloka, fourth pada. त्वद्भक्तिमागसि कृतोऽपि
कृतेऽपि कृपाञ्च शंसन्. Yes, yes. कृतोऽपि I said, no? धन्यवादः महोदय. धन्यवादः. नमस्ते भगिनी. नमस्ते भगिनी. अथ श्रीमन्नारायणीयं त्रयस्त्रिंशत्तमं दशकम् अम्बरीषोपाख्यानम् वैवस्वताख्यमनुपुत्र नभागजातनाभागनामक नरेन्द्रसुतोऽम्बरीषः सप्तार्णवावृतमहीदयितोऽपि रेमे त्वत्सङ्गिषु त्वयि च मग्नमनाः सदैव त्वत्प्रीतये सकलमेव वितन्वतोऽस्य भक्त्यैव देव न चिरादभृताः प्रसादम् येनास्य याचनमृतेऽप्यभिरक्षणार्थं चक्रं भवान् प्रविततार सहस्रधारम् त्वद्वादशी व्रतमथो भवदर्चनार्थं वर्षं ददौ मधुवने यमुनोपकण्ठे पत्न्या समं सुमनसा महतीर्वितन्वन् पूजां द्विजेषु विसृजन् पशुषष्टिकोटिम् तत्राथ पारणदिने भवदर्चनान्ते दुर्वाससास्य मुनिना भवनं प्रपेदे भोक्तु वृतश्च स नृपेण परार्थिशीलः मन्दं जगाम यमुना नियमान् विधास्यन् राज्ञाथ पारणमुहूर्त समाप्तिखेदात् पारैव पारणमकारि भवत्परेण प्राप्तो मुनिस्तदथ दिव्यदृशा विजानन् क्षिप्यन् धृतजटो विततान् कृत्या क्रुद्धोद्धृतजटो विततान् कृत्याञ्च तामसि धरा भुवनं दहन्तीम् अग्रेऽभिवीक्ष्य नृपतिर्न पदाच्च कम्पे त्वद्भक्तबाधमभिवीक्ष्य सुदर्शनन्ते कृत्यानलं शलभयन् मुनिमन्वधावीत् धावन्नशेषभुवनेषु भिया सपश्यन् विश्वत्र चक्रमपि ते गतवान् विरिञ्चम् कः कालचक्रमतिलङ्घयतीत्यपास्तः शर्वैययौ स च भवन्तमवन्दत्तैव भूयो भवन्निलयमेत्य मुनिनमन्तं प्रोचे भवानहमृषे ननु भक्तदासः ज्ञानन्तपश्च विनयान् वितमेव मान्यं याह्यम्बरीशपदमेव भजेति भूमन् तावत् समेत्य मुनिना स गृहीतपादः राजापसृत्य भवदस्त्र मसावनौषीत् चक्रे गते मुनिरदादखिलाशिषो स्मै त्वद्भक्तिमागसि कृतेऽपि कृपाञ्च शंसन् राजा प्रतीक्ष्य मुनिमेकसमामनाश्वान् सम्भोज्य
तं ऋषिं विसृजन् प्रसन्नं भुक्त्वा स्वयं त्वयि ततोऽपि दृढं रतोऽभूत् यायुज्यमाप च समां पवनेशपायाः इति श्रीमन्नारायणीये अम्बरीषोपाख्यानन्नाम त्रयस्त्रिंशत्तमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते Uttamam Bhagini. Only the last pada of 10th shloka. Will you please? सायुज्यमाप च समां पवनेशपायाः Uttamam. धन्यवादः भगिनी. धन्यवादः नमस्ते भगिनी। नमस्ते भगिनी. अतः श्रीमन्नारायणीयं त्रयस्त्रिंशत्तमं दशकम् अम्बरीषोपाख्यानम् वैवस्वताख्यमनुपुत्रनभागनामकनरेन्द्रसुतोऽम्बरीषः सत्तार्णवावृतमहीदयितोऽपि रेमे वत्सङ्गिषित्वयि च मग्नमनः सदैव त्वत्प्रीतये सकलमेव वितन्वतोऽस्य भक्त्यैव देव न चिरादभृताः प्रसादम् येनास्य याचनमृतेऽप्यभिरक्षणार्थम् चक्रं भवान् प्रविततारसहस्रधारम् सद्वादशी व्रतमथो भवदर्चनार्थम् वर्षन् दधौ मधुवने यमुनोपकण्ठे हस्न्यासामं सुमनसा महती वितन्वन् पूजां द्विजेषु विसृजन् पशुषष्टिकोटिम् तत्राथ पारणदिने भवदर्चनान्ते दुर्वाससास्य मुनिना भवनं प्रपेदे भोक्तुवृतश्च सनुपेन परार्तिशीलः मन्दं जगाम यमुनान् नियमान् विधास्यन् राज्ञाथ पारणमुहूर्तसमाप्तिखेदात् वारैव पारणमकारि भवत्परेण प्राप्तो मुनिस्तदत दिव्यदृशा विजानन् क्षिप्यन् क्रुद्धो धृतजटो विततान कृत्यां च तामसि धरां वनं दहन्तीम् अग्रेऽभिवीक्ष्य नृपतिर्न पदाच्छकम्पे त्वद्भक्तबाधमभिवीक्ष्य सुदर्शनन्ते कृत्यानलं शलभयन् किमन्वधावीत् धावन्न शेषभुवनेषु भिया स पश्यन् विश्वत्र चक्रमपि ते गतवान् विरिञ्चम् ककालचक्रमतिलङ्घयतीत्यपास्तः शर्वय्ययौ स च भवन्तमवन्दतैव भूयो भवन्निलयमेत्य मुनिन्नमन्तम् प्रोचे भवानहर्षेणनुभक्तदासः ज्ञानन्तपश्च विनयान्वितमेव मान्यम् याह्यम्बरीशपदमेव भजेति भूमन् तावत् समेत्य मुनिना स गृहीतपादः राजापसृत्य भवदस्त्रमसावनौषीत् चक्रे गते मुनिरदाधखिलाशिषोऽस्मै तद्भक्तिमागसि कृतेऽपि कृपाञ्च संशन् राजा प्रतीक्ष मुनिमेकसमामनाश्वान्
सम्बोध्य साधुतं ऋषिं विसृजन् प्रसन्नं भुक्त्वा स्वयं त्वयि ततोऽपि दृढन् रतोऽभूत् सायुज्यमाप च स मां पवने सपायाः इति श्रीमन्नारायण्ये अम्बरीषोपाख्यानं नाम त्रयस्त्रिंशत्तमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते Only the 9th shloka, 4th pada, Bhagini. त्वद्भक्तिमागसि कृतेऽपि कृताञ्च शंसन् Shamsan. Okay, Sha and sa शंसन् are there, no? So need Okay. to pronounce it little carefully. Okay. Shamsan only. Okay, शंसन् That- धन्यवादः. धन्यवादः भगिनि